दशमस्कन्धः अथाष्टपञ्चाशत्तमोऽध्यायः 58 chapter from sloka 26. तुष्टो धनुरदात् अयाश्वेतां रथं नृप अर्जुनायाक्षयौ तु नौ वर्णचाभेद्यमस्त्रिभिः मोचितो वह्नि सभासख्य उपाहरत् दुर्योधनस्यास्ति जलस्थलदृशि भ्रमः यस्मिन् दुर्योधनस्यासि जलस्थलदृशि भ्रमः मयश्च मोचितो वह्ने सभासख्य उपाहरत् यस्मिन् दुर्योधनस्यासि जलस्थलदृशि भ्रमः समनुज्ञातः सुहृद्भिश्चानुमोदितः द्वारका भूयः सात्यकि प्रमुखैर्वृतः तथोपयेमे कालिन्दीं सुपुण्य वृक्ष ऊर्जिते परमानन्दं स्वानां परममङ्गलम् दुर्योधनवशानुगौ वरे स्वभगिनीं कृष्णे तक्ताम्यषेधताम् देव्यास्तनया मित्रविन्दा पितृष्वसुः हृतवान् कृष्णो राजन् राज्ञां प्रपश्यता नाम
कौसल्य आसीत् राजाति धार्मिकः नाम कौसल्यासीत् राजाधिधार्मिकः नाम कौसल्यासीत् राजाधिधार्मिकः सत्याभवत्कन्या देवी नाग्नजिती नृप सत्या भवत्कन्या देवी नाग्नजिती नृप तस्य सत्या भवत्कन्या देवी नाग्नजिती नृप नाम कौसल्यासीत् राजाधिधार्मिकः तस्य सत्या भवत्कन्या देवी नाग्नजिती नृप नतांसे कुलृपावोढुम् अचित्वा सप्तगो वृषान् शृङ्गान् सुदुर्दर्शान् वीरगन्धा सहान् खलान् वृषजिल्लभ्या भगवान् सत्वतां पतिः जगाम कौसल्यपुरं सैन्येन महतावृतः पतिः प्रीतः प्रत्युत्थानासनादिभिः हरिहरेणापि गुरुणा पूजयन् प्रतिनन्दितः विलोक्याभिमतं समागतम् कन्या च कमेरमापतिम् उदयं मे पतिराशिषो मलाः सत्या यदि मे धृतो व्रतैः पंकजरज शिरसा विभर्ति नीरब्जस्य गिरिशः सह लोकपालैः तनु स्वकृत सेतु परीत्सयेषः ददत्स भगवामवकेन तुष्येत् यद्बालवङ्ग
पुनरित्याह नारायण जगत्पते इदं पुनरित्याह नारायण जगत्पते अर्चितं पुनरित्याह नारायण जगत्पते आत्मानन्देन पूर्णस्य करवाणि किमल्पकः आत्मानन्देन पूर्णस्य करवाणि किमल्पकः आत्मानन्देन पूर्णस्य करवाणि किमल्पकः अर्चितं पुनरित्याह नारायण जगत्पते आत्मानन्देन पूर्णस्य करवाणि किमल्पकः सुत उवाच उवाच श्रीसुत उवाच भगवान् हृष्टः कृतासन परिग्रहः भगवान् कृष्णः कृतासन परिग्रहः तमाह भगवान् कृष्णः कृतासन परिग्रहः वीरया वाचा सस्मितं कुरु नन्दन गम्भीरया वाचा सस्मितं कुरु नन्दन मेघगम्भीरया वाचा सस्मितं कुरु नन्दन श्रीभगवान् तमाह भगवान् कृष्णः कृतासन परिग्रहः मेघगम्भीरया वाचा सस्मितं कुरु नन्दन भगवानुवाच भगवानुवाच श्रीभगवानुवाच नरेन्द्रयाज्ञा कविभिर्विगर्हिता नरेन्द्रयाज्ञा कविभिर्विगर्हिता नरेन्द्रयाज्ञा कविभिर्विगर्हिता राजन्यबन्धो निजधर्मवर्तिनः राजन्यबन्धा निजधर्मवर्तिनः राजन्यबन्धा निजधर्मवर्तिनः तथापि याचेतव सौहृदेच्छया तथापि याचेतव सौहृदेच्छया तथापि याचेतव सौहृदेच्छया त्वदीयां न हि शुल्कदा वयम् श्रीभगवानुवाच नरेन्द्रयाज्ञाय कविभिर्विगर्हिता राजन्यबन्धा निजधर्मवर्तिनः तथापि याचेतव सौहृदेच्छया कन्यां त्वदीयां न हि शुल्कदा वयम् राजोवाच राजोवाच तेभ्यधिको नाथ कन्यावरैः सितः नाम्नो यस्याङ्गे श्रीर्वसति अनपायिनी तस्माभिः कृतः पूर्वं समयः सात्वतर्षभ वीर्यपरीक्षार्थं कन्यावरपरीप्सया पूर्वं समयः सात्वतर्षभा कन्यावरपरीक्षया सप्तैते गोवृषा वीर दुर्दाता दुरवग्रहाः भग्नासु बहवो भिन्नगात्रा नृपात्मजाः एते भग्नासु बहवो भिन्नगात्रा नृपात्मजाः
त्वयैव यदुनन्दन परो भवानभिमतो दुहितुर्मे श्रियः पते समयमाकर्ण्य बद्ध्वा परिकरं प्रभुः सप्तधा कृत्वा न्यगृह्णालीलयैव ताम् दामभिशौरिः हतौ जसः लीलया बद्धान् बालो दारुमयान्यथा प्रीतः सुतां राजा ददौ कृष्णाय विस्मितः प्रत्यगृह्णात् भगवान् विधिवत् सदृशीं प्रभुः यस्य दुहितुः कृष्णं लब्ध्वा प्रियं पतिम् देहिरे परमानन्दं जातश्च परमोत्सवः ेर्यानकानेदुः गीतवाद्यद्विजाशिषः नार्यः प्रमुदिताः सुवासस्रगलङ्कृताः सहस्राणि पारिबर्हमदाद्विभुः गतीना त्रिसाहस्रं निष्कग्रीवसुवाससा
नागसहस्राणि नागात् शतगुणान् रथान् नागसहस्राणि नागात् शतगुणान् रथान् नागसहस्राणि नागात् शतगुणान् रथान् शतगुणान् अश्वान् अश्वात् शतगुणान् नरान् शतगुणान् अश्वान् अश्वात् शतगुणान् नरान् शतगुणान् अश्वान् अश्वात् शतगुणान् नरान् नागसहस्राणि नागात् शतगुणान् रथान् शतगुणान् अश्वान् अश्वात् शतगुणान् नरान् रथमारोप्य महत्या सेनया वृतौ रथमारोप्य महत्या सेनया वृतौ रथमारोप्य महत्या सेनया वृतौ मेघ प्रक्लिन्न हृदयो यापयामास कोसलः हृदयो यापयामास कोसलः स्नेहं प्रक्लिन्न हृदयो यापयामास कोसलः दम्पते रथमारोप्य महत्या सेनया वृतौ स्नेहं प्रक्लिन्न हृदयो यापयामास कोसलः तत्रैतद्रुरुदुर्भूपानयन्तं पतिकन्यका वेदद्रुरुदुर्भूपानयन्तं पथिकन्यकाम् वेदद्रुरुदुर्भूपानयन्तं पथिकन्यकाम् वीर्यासु दुर्मर्षा यदुभिर्गो वृषैः पुरा दशरव्रातान् बन्धुप्रियकृदर्जुनः कालयामास सिंहक्षुद्रमृगानिव हरिवर्गमुपागृह्य द्वारकामेत्य सत्यया यदूनां वृषभो भगवान् देवकीसुतः उपसूते सुता भद्राम् उपयेमे पितृष्वसुः भ्रातृभिर्दत्ताम् कृष्णस्पन्तर्दनादिभिः मद्राधिपतेः लक्ष्मणां लक्षणैर्युता वरे जहारैकः स सुपर्णः सुधाविव चैवं विदा भार्या
कृष्णस्यास्त्यं सहस्रशः एवं विधा भार्याः कृष्णस्यास्त्यं सहस्रशः अन्यान् विधा भार्याः कृष्णस्यास्त्यं सहस्रशः एवं हत्वा तन्निरोधादाहृताश्चारुदर्शनाः ओम दत्ता तन्निरोधादाहृताश्चारुदर्शनाः ओम दत्ता तन्निरोधादाहृताश्चारुदर्शनाः अन्यान् विधा भार्याः कृष्णस्यास्त्यं सहस्रशः ओम दत्ता तन्निरोधादाहृताश्चारुदर्शनाः इति श्रीमद्भागवते महापुराणे श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां दशमस्कन्धे उत्तरार्धे अष्टमगिषि उद्वाहो नाम अष्टपञ्चाशत्तमोऽध्यायः